श्री स्वामी समर्थ. श्री भगवान उवाच. ऊर्ध्वमूलमधःशाखाम् अश्वत्थं प्राहुरव्यम् छन्दांसि यस्य पर्णानि यस्तं स वेद स वेदवित्. अधश्चौद्रां प्रसुता तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः. अधश्च मूलाननुसन्ततानि कर्मानुबन्धनी मनुष्यलोके. न रूपमस्येह तथोपलभ्यते नान्ते न चादिर्न सम्प्रतिष्ठाम्. अश्वत्थमेनं सुविरूढमूल असङ्गशस्त्रेण दृढेन छित्त्वा. तत्पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः. त्वमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसुता पुराणी. निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्य कामः. द्वन्द्वैर्मुक्ता सुखदुःखसङ्गे गच्छन्त मूढा पदमव्यन्तत. न तद्भासते सूर्यो न शशाङ्को न पावकः. यद्गत्वा न निवर्तन्ते तद्धाम परमं मम. ममैवांशो जीवलोके जीवभूतः सनातनः. मनः षष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति. शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः. गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्. श्रोत्रं चक्षुः स्पर्शेन च रसनं घ्राणमेव च. अधिष्ठानाय मनश्चायं विषयानुपसेवते. उत्क्रान्मतं स्थितं वापि भुञ्जानं वा गुणान्वितं. विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः. यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं. यतन्तोऽप्यत्कृतात्मानो नैनं पश्यन्त चेतसः. यदादित्यगतं तेजो जगद्भासयतेऽखिलं. यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विदधि मामकम्. गामाविश्य च भूतानि धारयाम्यहमोजसां. पुष्णानि चौषधीः सर्वाः सोमो भूत्वा रसात्मकः. अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः. प्राणापानसमायुक्तः पचायन्नं चतुर्विधं. सर्वस्य चाहं हृदि सन्निविष्टो मतः स्मृतिर्ज्ञानमपोहन च. वैद्य च सर्वरहमेव वैद्यो वेदान् कृद्वेदविदेव चाहं. द्वामीमो पुरुषो लोके क्षराक्षर एव च. क्षरः सर्वाणि भूतानि कुटस्थोऽक्षर उच्यते. उत्तम पुरुषस्त्वन्ये परमात्मेति उदाहृतः. यो लोकत्रयमाविश्य बिभर्त्य वैश्वरः. अस्माक्षरमतितोऽहम् अक्षरादपि चोत्तमः. अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमम्. यो मामेवमसम्मूढो जानाति पुरुषोत्तमम् स सर्वविद्वदति मां सर्वभावेन भारतम्. इति गुह्यतमं शास्त्रमिदमुक्तं मया नघम्. एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारतम्. ॐ तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तम योगो नाम 15. गीता गंगा गायत्री सीता सत्या सरस्वती. ब्रह्मविद्या ब्रह्मवल्ली त्रिसन्ध्या मुक्तगेहिनी. अर्धमात्राचिदानन्दा भवग्निभयनाशिनी. वेदत्रया परा अनन्ता तत्त्वार्थज्ञानमञ्जरी.